संवार्ता जनवरी मासस्य विशिष्टं वार्तापत्रं वृत्तनिवेदिका डॉक्टर श्रीवरदा माळगे। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन 24,200 तथा 25,200 महाकवि कालिदास संस्कृतव्रति राष्ट्रियपुरस्काराः सद्यः एव उदघोषिष्यत। तत्र अंतर्राष्ट्रीय संस्कृत विद्वत् संवर्गे प्रोफेसर सरोजा भाटे पुणे तथा प्रोफेसर माधव देशपांडे कैलिफोर्निया अमेरिका इत्येताभ्यां ज्येष्ठ संस्कृत विद्वत् संवर्गे प्रोफेसर कालूरी हनुमन्तरावः सिकंदराबाद तथा प्रोफेसर कृष्णकांत शर्मा वाराणसी इत्येताभ्यां युवा संस्कृत विद्वत् संवर्गे प्रोफेसर वीरनारायण पाण्डुरङ्गी बेङ्गलूरु तथा संभाषण संदेश इति पत्रिकायाः सम्पादकः डॉक्टर सचिन कठाळे नागपुरम् इत्येताभ्यां च उद्घोषिताः पुरस्काराः प्रदास्यन्ते। भारतीयज्ञानपरम्परायाः क्षेत्रे संस्कृतविश्वविद्यालयः मानकरूपेण प्रतिष्ठितः भवेत् इति कुलगुरुः डॉक्टर अतुलवैद्यः प्रजासत्ताकदिनावसरे सन्देशे अकथयत्। कविकुलगुरु कालिदास संस्कृतविश्वविद्यालयस्य सङ्गणकविज्ञानविभागेन ज्ञानस्रोतकेन्द्रस्य सहकार्येण स्पर्धापरीक्षाकक्षान्तर्गतं स्पर्धापरीक्षायाः सिद्धता इति विषयस्य कार्यशाला आयुज्यत। अस्यां कार्यशालायां ग्रन्थालयस्य साहाय्येन केन्द्रस्तरे राज्यस्तरे विविधेषु पदेषु नियुक्तानां 11 विद्यार्थीनां विश्वविद्यालयेन विशेषः सत्कारः कृतः। अस्यै कार्यशालायै ग्रन्थपाल डॉक्टर दीपक कापडे वर्यस्य मार्गदर्शनं लब्धम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य नाशिक परिसरे सद्यः एव महाराष्ट्र राज्यस्तरीय शास्त्रस्पर्धा समपद्यत। तत्र विश्वविद्यालयस्य 27 छात्राः विविधासु शास्त्रीयस्पर्धासु सहभागिनः अभवन्। तेषु 11 छात्राः राज्यस्तरीयस्पर्धायां प्रथमं स्थानं, 9 छात्राः च द्वितीयं स्थानं प्राप्नुवन्। प्रथमस्थानप्राप्ताः सर्वे छात्राः मार्च मासे काञ्चीपुरे आयोजयिष्यमाणायाम् अखिलभारतीयशास्त्रस्पर्धायां स्वीयं शास्त्रनैपुण्यं प्रदर्शयिष्यन्ति। इम्वर्स् AI तथा भारतीय GPT इति संस्थाभ्याम् आन्तरवासिता प्रशिक्षणार्थं साक्षात्कारमाध्यमेन विश्वविद्यालयस्य 25 छात्राः चिताः। एषा प्रक्रिया विश्वविद्यालयस्य आन्तरवासिता कक्षेण सञ्चालिता। विश्वविद्यालयस्य संलग्नमहाविद्यालयस्य छात्रवीरराजे सम्भाजी प्रशासकीय सेवा महाविद्यालयस्य मोर्वा चन्द्रपुर विद्यार्थी पवनः मेढे स्टाफ सिलेक्शन कमीशन द्वारा CRPF इत्यत्र निरीक्षकत्वेन चितः। माननीयः कुलसचिवः डॉक्टर रोशन अलोने तस्य सत्कारं कृत्वा अभिनन्दनं कृतवान्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य आधुनिकभाषा विभागेन आयोजितस्य मराठीभाषा संवर्धनपक्षस्य उद्घाटनप्रसङ्गे प्रमुखवक्ता डॉक्टर श्रीपाद जोशी वर्यः अभिजातमराठीभाषा तथा संवर्धनस्य दिशा इति विषयकम् अभ्यासपूर्णं व्याख्यानं प्रस्तुतवान्। मराठीभाषा विकासप्राधिकरणस्य स्थापना भवति चेत् योजनाबद्धरूपेण मराठीभाषायाः संवर्धनं सम्भवेत् इति तेन प्रत्यपादि। भारतीयनारी विश्वस्तरे स्वकर्तृत्वेन आदरणीया अस्ति इति प्रतिपादयन्ती भारती परिषदः मुख्यसंयोजिका प्रोफेसर शिवानी नारी से नारायणी इति संवादमञ्चः सर्वासां नारीणां संवादाय उपयुक्तः अस्ति इति विश्वविद्यालयेन आयोजिते स्वयंसिद्धा स्त्रीप्रेरणा-महोत्सवे प्रत्यपादयत्। पूर्णं गणितमण्डलेन अन्वेष देवुलपल्ली इत्यस्य उपयोजितगणितशास्त्रविषये विशेषव्याख्यानं समायोज्यत। स्वामी विवेकानंद जयंती प्रसंगे प्रोफेसर पराग जोशी वर्यः स्वामी विवेकानन्दः भारतस्य सशक्तीकरणाय आत्मनिर्भरतायै च दिशम् अदिशत् इति प्रतिपादितवान्।
स्वामी विवेकानंद जयंती निमित्तं भारतबोधप्रज्ञाप्रवाहग्रन्थाध्ययनकार्यशालायाः उद्घाटनप्रसङ्गे प्रोफेसर् हरेकृष्णः अगस्तिः कार्यशालां प्रशंसन् अवादीत् यत् इयं ग्रन्थाध्ययनकार्यशाला स्वामीविवेकानन्दस्य शिक्षणेन आत्मविकासः इति विचारस्य प्रायोगिकः उपक्रमः अस्ति। महाराष्ट्रशासनस्य कौशल्यविकास-रोजगार उद्योजकता नावीन्यता विभागः, महाराष्ट्रराज्यकौशल्यविकास-सोसैटी मुम्बै तथा कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयस्य वेदवैदिकविज्ञानविभागः इत्येषां संयुक्तविद्यमाने नाशिके 21-दिवसीयः कर्मकाण्डप्रशिक्षणवर्गः सफलतया सम्पन्नः। विश्वविद्यालयस्य संस्कृतभाषासाहित्यविभागेन श्री समर्थ वाग्देवतामन्दिरं धुळे इत्यस्य सहयोगेन रामेण रामदासेन लिखितं वाल्मीकिरामायणम् इत्याख्या एकदिवसीया समीक्षणात्मका अध्ययनकार्यशाला आयोजिता। अस्यां कार्यशालायां प्रोफेसर् नन्दापुरी, श्री शरद कुबेरः, डॉक्टर नीलेश जोशी तथा डॉक्टर प्रसाद भण्डारी इत्येतैः मार्गदर्शनं व्यधायि। सामाजिक बान्धिलकी फाउण्डेशन् नागपुरद्वारा प्रोफेसर् ऋषिकेश दलाई, प्रोफेसर् राजश्री मेश्राम तथा डॉक्टर माधवी पाटिल इत्येते भारतरत्न डॉक्टर बाबासाहेब आम्बेडकर राज्यस्तरीय गुरुवर्य पुरस्कारेण सममानीषत। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य शोधच्छात्रा राधिका वझलवार आविष्कार 25-2000 इति शोधस्पर्धायां PPG संवर्गे द्वितीयस्थानम् अर्जितवती, प्रमाणपत्रं स्मृतिचिह्नं च प्राप्तवती। इफेक्ट्स् ऑफ संस्कृत syllables chanting on stress in breast cancer patients undergoing chemotherapy इति विषये भाविने संशोधनाय 1,00,000 च पारितोषिकं प्रदाय गौरवान्विता सा। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य रत्नागिरिस्थेन भारतरत्न डॉक्टर पाण्डुरंग वामन काणे संस्कृताध्ययन केन्द्रेण भारतीय भाषा समिति शिक्षा मंत्रालय भारत सर्वकारस्य संयुक्त तत्त्वावधाने तथैव गोग्टे जोगळेकर महाविद्यालयस्य संस्कृत विभागः, रत्नागिरी जिल्हा परिषदः, माध्यमिक शिक्षण विभागः, रत्नागिरी संस्कृत शिक्षण मण्डलं च इत्येतेषां सहयोगेन एकदिवसीया सरलमानक संस्कृत कार्यशाला सफलतां नीता। तत्प्रसङ्गे संस्कृतभारत्याः गीताशिक्षणकेन्द्रस्य प्रमुखाः मान्याः श्री शिरीष भेडस्गावकर वर्याः मार्गदर्शनम् अकुर्वन्। संवार्ता समाप्ता। शुभदिनम्।